साक्षि मल्लिकार्जुनचालिसा सेवितं श्रीशैलिङ्गं शिरसा नमामि भ्रमरीनादमोदित भ्रमराम्बिका समेतं श्रीदिव्यलिङ्गं मनसा स्मरामि मल्लिकार्जुननाममनन्तमहिमोपेतं श्रीशैललिङ्गं शिरसा नमामि चतुर्वेदनिलयं सकलसम्पत्कारणं श्रीदिव्यलिङ्गं मनसा स्मरामि मल्लिनाथनाम ज्योतिर्लिङ्गं श्रीशैलिङ्गं शिरसा नमामि भूमण्डलनाभिप्रदेशौ श्रीशक्तिपीठं श्रीदिवलिङ्गं मनसा स्मरामि श्रीरामप्रतिष्ठित सहस्रलिङ्गं श्रीशैलिङ्गं शिरसा नमामि सीतामाता प्रतिष्ठित सहस्रलिङ्गं श्रीदिव्यलिङ्गं मनसा स्मरामि श्रीपञ्चलिङ्गं श्रीशैललिङ्गं शिरसा नमामि सहस्रलिङ्गं श्रीदिव्यलिङ्गं मनसा स्मरामि श्रीशिवानन्दलहरी जन्मक्षेत्रम् श्रीशैललिङ्गं शिरसा नमामि दक्षाध्वराध्वंसं अक्षया श्रीदिव्यलिङ्गं मनसा स्मरामि सकलोकाराज्यं भक्तमोक्षदं श्रीशैललिङ्गं शिरसा नमामि शिवपञ्चमुखोद्भव जलपुनीतो श्रीदिव्यलिङ्गं मनसा स्मरामि भक्तकेसप्पवरदं अटिकेश्वरलिङ्गं श्रीशैललिङ्गं शिरसा नमामि भक्तकैवल्यदं शिखरेश्वरलिङ्गं श्रीदिव्यलिङ्गं मनसा स्मरामि सकलराजाचिता श्रीदिव्यलिङ्गं श्रीशैललिङ्गं शिरसा नमामि मन्मधजितसुन्दरं मनोज्ञरूपं श्रीदिव्यलिङ्गं मनसा स्मरामि अर्धनारीश्वरम् आदिदेवं श्रीशैललिङ्गं शिरसा नमामि अभिषेकप्रियं इन्दुशेखरो श्रीदेव्यलिङ्गं मनसा स्मरामि बिल्वार्चनाप्रियं भस्मलेपितलिङ्गं श्रीशैललिङ्गं शिरसानमामि पार्वतीपरिवेष्टित अर्धशरीरो श्रीदेवयलिङ्गं मनसा स्मरामि पापनाशकं फणिभूषितलिङ्गं श्रीशैललिङ्गं शिरसा नमामि रुद्राक्षमालाधरं पवित्रलिङ्गं श्रीदिव्यलिङ्गम् मनसा स्मरामि वृद्धमल्लिकार्जुनम् अम्बिकासमेतं श्रीशैलिङ्गं शिरसानमामि सिरिगिरिनायकं सिरिप्रदातं श्रीदिव्यलिङ्गं मनसा स्मरामि जटामकुटधरम् जङ्गमारूपं श्रीशैलिङ्गं शिरसानमामि शिखरेश्वरक्षेत्रं सुवर्णशृङ्गं श्रीदेव्यलिङ्गं मनसा स्मरामि पुनर्जन्मरहितमोक्षद्वारं श्रीशैलिङ्गं शिरसानमामि मृत्युञ्जयं सर्वदारिद्र्यनाशं श्रीदुयलिङ्गं मनसा स्मरामि नवाहनं नाट्यविलोलं सिरसानमामे, शिरसा नमामि त्रिपुरान्तकविलसिततूर्पुद्वारं श्रीदुयलिङ्गं मनसा स्मरामि सिद्धवटनामा दक्षिणद्वारं श्रीशैलिङ्गं शिरसानमामि जोगुलाम्बाविलसितपश्चिमद्वारं श्रीशैलिङ्गं शिरसा नमामि उमामहेश्वरम् उत्तरद्वारं श्रीदिव्यलिङ्गं मनसा स्मरामि स्कन्दसोमेश्वरम् आग्नेयद्वारं श्रीदिव्यलिङ्गं मनसा स्मरामि पुष्पगिरितीर्थं नैरुतिद्वारं श्रीशैललिङ्गं शिरसा नमामि सङ्गमेश्वरमहाक्षेत्रं वायुव्यद्वारं श्रीदिव्यलिङ्गं मनसा स्मरामि एलेश्वरमहालिङ्गम् ईशान्यद्वारं श्रीशैलिङ्गं शिरसानमामि शरणुशरणु श्रीमल्लिकार्जुनं श्रीदिव्यलिङ्गं मनस स्मरामि श्रीशैलिङ्गं श्रीशैललिङ्गं श्रीशैलिङ्गं शिरसानमामि श्रीदिव्यलिङ्गं मनसा स्मरामि श्रीदिव्यलिङ्गं मनसा स्मरामि श्रीशैलिङ्गं शिरसा नमामि श्रीमल्लिकार्जुनचालीसा समाप्तम् इति सर्वं श्रीशिवार्पणमस्तु सर्वे जना सुखिनो भवन्तु